నా యూట్యూబ్ ఛానల్ చూస్తున్న మీ అందరికీ స్వాగతం సుస్వాగతం వారాహి నవరాత్రులలో వారాహిదేవి యొక్క ఆరాధన విశేషమైన ఇస్తుంది వారాహిదేవి నవరాత్రులలో స్వప్న మంత్రి నిష్టగా పఠించిన వారికి అమ్మవారు కలలో కనిపిస్తుంది కనుక ఈ మంత్రాన్ని పఠించి వారాహీదేవి అనుగ్రహానికి పాత్రలో మంత్రం ॐ नमो नमोवाराहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वााहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाराहि घेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ नमो म्रीं नमोवाराहि गेरेस्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाराहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वााहि घेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ नमो नमोवाराहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाराहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाराहि गेरे स्वप्नं ठहटः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहठः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठहटः स्वाहा ॐ म्रीं नमो वाहि गेरे स्वप्नं ठः स्वाहा ॐ रीं नमो वाराहि गेरे स्वप्नं टः ठः स्वाहा